सर्वविद्यानां दक्षिणामूर्तये नमः। वागर्भाविव संवृत्तौ वागर्थप्रतिपत्तये जगतपितरौ वन्दे पार्वती परमेश्वरौ। चित्रं वरदरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरुस्मौनव्याख्यानं शिष्यास्त्वच्छिन्नसंशयाः। 6641 6641 14ஆம் பஞ்சாதி. இன்றைக்கும் பஞ்சாதியாக சொல்கிறோம். ஓம் ஸ்பேன வேதிமுத்தந்தி ரசாக்ஷேண விமிமீதே யூபம் மினோதி த்ரிவ்ருதமேவ வஜ்ரகம் சம்ப்ரத்ய ப்ராத்ரவ்யாய பிரஹரதி ஸ்த்ருத்யை யதந்தர்வேதி மினுயாத்தேவலோகமபிஜயேத்யத்பஹிர்வேதி மனுஷ்யலோகம் வேத்யந்தஸ்ய சந்தௌ மினோத்யுபயோர்லோகயோரபிஜித்ய उपरसंहितां मिनुयात् पितृलोककामस्य रशनसंहितां मनुष्यलोककामस्य चशालसंहितामिन्द्रियकामस्य सर्वान् समान् प्रतिष्ठाकामस्य ये त्रयो मध्यमास्तान् समान् पशुकामस्यैतान् वै। मनुष्यलोककामस्य चशालसंहितामिन्द्रियकामस्य सर्वान् समान् प्रतिष्ठाकामस्य ये त्रयो मध्यमास्तान् समान् पशुकामस्यैतान् वै। स्येन वेदि बुद्धन्ति रथाक्षेण विविनीते यूपं विनोदि त्रतमेव वज्रकं संवृत्य प्रारव्याय प्रहरति यदन्तर्वेदि विनुयादेवलोकमभिजयेद्यद्बहिर्वेदि मनुष्यलोकवेद्यन्तस्य सन्धौ मिनोत्युभयोर्लोकयोरभिजित्या उपरसंहितां मिनुयात् पितृलोककामस्य रशनसंहितां मनुष्यलोककामस्य चशालसंहितामिन्द्रियकामस्य सर्वान् समान् प्रतिष्ठाकामस्य ये त्रयो मध्यमास्तान् समान् पशुकामस्यैतान् वै। अनुपशव उपतिष्ठन्ते पशुमानेव भवति व्यतिषधेदितरान् प्रजयैवैनं पशुभिर्व्यतिषजति यं कामयेत प्रमायुकस्यादिति गर्तमिदं तस्य मिनुयादुत्तरार्ध्यं वर्षिष्ठमतः प्रसीयागं समेषा वै। गर्तमिद्यस्यैवं मिनोति ताजक् प्रमीयते दक्षिणार्ध्यं वर्षिष्ठं मिनुयात् सुवर्गकामस्याथ रसीयागं समाक्रमणमेव तत्सेतुं यजमानः कुरुते सुवर्गस्य लोकस्य समष्ट्यै। समाक्रमणमेव तत्सेतुं यजमानः कुरुते सुवर्गस्य लोकस्य समष्ट्यै। अनुपशव उपतिष्ठन्ते पशुमानेव भवति व्यतिषदेदितरान् प्रजयैवैनं पशुभिर्व्यतिषते
धियं कामयेत प्रमायुकस्यादिति कर्तमिदं तस्य विनुयादुत्तराज्ञमुपरिशिष्टमद तदीयागं समेषा वै कर्तमिद्यस्यैवं विनोदि राजप्रणीयते दक्षिणाद्यमुपरिशिष्टं विनुया सुवर्गकामस्यादग्रसीयागं समाक्रमणमेव तत्सेतु यजमानः कुरुते सुवर्गस्य लोकस्य समष्टिः यदेकस्मिन् यूपे त्वेरशने परिव्ययति तस्मादेको द्वे जाये विन्दते यन्नैकागं रशनान् द्वयोर्यूपयोः परिव्ययति तस्मान्नैकाद्वौपति विन्दते यं कामयेतस्त्र्यस्य जायेतेत्युपान्ते तस्य व्यतिषजेत् श्रेवास्य जायते यं कामयेत पुमानस्य जायेतेत्यान्तं तस्य प्रवेष्टयेत् पुमानेवास्य कुमारस्य जायेते यान्तं तस्य प्रवेष्टयेत् पुमानेवास्य यदेकस्मिन् यूपे द्वेदशने परिव्ययति तस्मादेको द्वे जाये विन्दते यन्नैकागं रशनां द्वयोर्यूपयोः परिव्ययति तस्मान्नैकागौपदी विन्दते यं कामयेतस्य जायेतेत्युपान्ते तस्य व्यतिषते श्रेवास्य जायते यं कामयेत पुमानस्य जायेते यान्तं तस्य प्रवेष्टयेत् पुमानेवास्य जायते सुरा वै देवान् दक्षिणत उपानयन्तान् देवा उपशयेनैवापानुदन्त ततुपशयस्योपशयत्वं यद्दक्षिणत उपशय उपशये भ्रातृव्यापनोत्यै सर्वे वा अन्ये योपाः पशुमन्तोऽथोपशय थोपशय एवा पशुस्तस्य यजमानः पशुर्यन्न निर्दिशेदार्तिमार्चेत् यजमानोऽसौ ते पशुरिति निर्दिशेद्यन्विष्याद्यमेव जायते सुरा वै देवान् दक्षिणत उपानयन्तान् देवा उपशयेनैवापानुदन्त तदुपशयस्योपशयत्वं यद्दक्षिणत उपशय उपशये भ्रातृव्यापनुत्यै सर्वेवा अन्ये यूकाः पशुमन्तोऽथोपशय एवा पशुस्तस्य यजमानः पशुर्यन्न निर्दिशेदातिमार्त्यै यजमानोऽसौ ते पशुरिति निर्दिशेद्यं दृश्याद्यमेव जायते सुरा वै देवान् दक्षिणत उपानयन्तान् देवा उपशयेनैवापानुदन्त तदुपशयस्योपशयत्वं यद्दक्षिणत उपशय उपशये भ्रातृव्यापनुत्यै सर्वे वा अन्ये यूपाः पशुमन्तोऽथोपशय एवा पशुस्तस्य यजमानः पशुर्यन्न निर्दिशेदातिमार्त्यै यजमानोऽसौ ते पशुरिति निर्दिशेद्यं दृश्याद्यमेव द्वेष्टितमस्मै पशुर्निर्दिशति यदि न द्विष्यादाखुस्ते पशुरिति ब्रूयान्न ग्राम्यान् पशून् हिनस्ति नारण्यान् प्रजापतिः प्रजा असृजत सोऽन्नाद्येन व्यार्ध्यत स एतामेकादशिनीमवश्यत्तया वै सोऽन्नाद्यमवारुन्ध
यद्दशयूपा भवन्ति दश अक्षरा विराडन्नौ विराड् विराजैवान्नाद्यमवरुन्धे द्वेषितमस्मै पशुं निर्दिशति यदि न दृश्यादाहुस्ते पशुरिति ब्रूयान्न ग्राम्यान् पशून् इहस्तिनारण्यान् प्रजापतिः प्रजा असृजदसोऽन्नाद्येन व्याप्यदस एतामेकादशिनीमवश्यत्तया वैसोऽन्नाद्यमारुन्धयद्दशयूपा भवन्ति दशाक्षरा विराडन्नौ विराड् विराजैवान्नाद्यमवरुन्धे वेष्टितमस्मै पशुन्निर्दिशति यदि न दृश्यादाहुस्ते पशुरिति ब्रूयान्न ग्राम्यान् पशून् इहस्तिनारण्यान् प्रजापतिः प्रजा असृजत सोऽन्नाद्येन व्याप्यदस एतामेकादशिनीमवश्यत्तया वैसोऽन्नाद्यमवारुन्धयद्दशयूपा भवन्ति दशाक्षरा विराडन्नौ विराड् विराजैवान्नाद्यमवरुन्धे य एकादशस्तन एवास्यै स दुह एवैनान्तेन वज्रो वा एषा सम्मीयते यदेकादशि नीसेश्वरा पुरस्तात् प्रत्यञ्चं यज्ञगं सम्मर्दितोर्यत्पात्नीवतं मिनोति यज्ञस्य प्रत्युत्तभ्यै स यत्त्वाय यदेकादशस्तन एवास्यै स दुह एवैनान्तेन वज्रो वा एषा सम्मीयते यदेकादशि नीसेश्वरा पुरस्तात् प्रत्यञ्चं यज्ञगं सम्मर्दितोर्यत्पात्नीवतं मिनोति यज्ञस्य प्रत्युत्तभ्यै स यत्त्वाय यदेकादशस्तन एवास्यै स दुह एवैनान्तेन वज्रो वा एषा सम्मीयते यदेकादशि नीसेश्वरा पुरस्तात् प्रत्यञ्चं यज्ञगं सम्मर्दितोर्यत्पात्नीवतं मिनोति यज्ञस्य प्रत्युत्तभ्यै स यत्त्वाय वै समष्ट्यै पुमानेवास्य यमेवरुन्धे त्रिकंशच्च वै समष्ट्यै पुमानेवास्य यमेवरुन्धे त्रिकंशच्च वै समष्ट्यै पुमानेवास्य यमेवरुन्धे त्रिकंशच्च प्रजापतिः प्रजा असृजत सरिरिचानो मन्यत स एतामेकादशिनीमपश्यत् तया वै स आयुरिन्द्रियं वीर्यमात्मन्न दत्त प्रजा इव खलु वा एष सृजते यो यजते स एतर्हिरिचान इव यदेशैकादशिनी भवत्यायुरेव तयेन्द्रियं वीर्यं यजमान आत्मन्धत्ते प्रैवाग्नेयेन वापयति मिथुनगं सारस्वत्या करोति रेतः प्रजापतिः प्रजा असृजत सरिरिचानो मन्यत स एतामेकादशिनीमपश्यत् तया वै स आयुरिन्द्रियं वीर्यमात्मन्न दत्त प्रजा इव खलु वा एष सृजते यो यजते स एतर्हिरिचान इव यदेशैकादशिनी भवत्यायुरेव तयेन्द्रियं वीर्यं यजमान आत्मन्धत्ते वैवाग्नेयेन वापयति तुनगं सारस्वत्या करोति रेतः प्रजापतिः प्रजा असृजत सरिरिचानो मन्यत स एतामेकादशिनीमपश्यत् तया वै स आयुरिन्द्रियं वीर्यमात्मन्न दत्त प्रजा इव खलु वा एष सृजते यो यजते स एतर्हिरिचान इव यदेशैकादशिनी भवत्यायुरेव तयेन्द्रियं वीर्यं यजमान आत्मन्धत्ते प्रैवाग्नेयेन वापयति तुनगं सारस्वत्या करोति रेतः सौम्येन
दधाति प्रजनयति पौष्णेन वा बृहस्पत्यो भवति ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मणैवास्मै प्रजाः प्रजनयति वैश्वदेवो भवति वैश्वदेव्यो वै प्रजाः प्रजा एवास्मै प्रजनयतीन्द्रियमेवैन्द्रेणावरुन्ध्ये विषं मारुतेनौजो बलमैन्द्राग्नेन प्रसवाय सावित्रो निर्वरुणत्वाय वारुणो मध्यत ऐन्द्रमालवते मध्यत एवेन्द्रियं यजमाने दधाति सौम्येन ददाति प्रजनयति पौषेण बृहस्पत्यो भवति ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मणैवास्मै प्रजाः प्रजनयति वैश्वदेवो भवति वैश्वदेव्यो वै प्रजाः प्रजा एवास्मै प्रजनयतीन्द्रियमेवैन्द्रेणावरुन्धे विषं मारुतेनौजो बलमैन्द्राग्ने न प्रसवाय सावित्रो निर्वरुणत्वाय वारुणो मध्यत ऐन्द्रमालपते मध्यत एवेन्द्रियं यजमाने ददाति पौष्णेन ददाति प्रजनयति पौष्णेन वा बृहस्पत्यो भवति ब्रह्म वै देवानां बृहस्पतिर्ब्रह्मणैवास्मै प्रजाः प्रजनयति वैश्वदेवो भवति वैश्वदेव्यो वै प्रजाः प्रजा एवास्मै प्रजनयतीन्द्रियमेवैन्द्रेणावरुन्धे विषं मारुतेनौजो बलमैन्द्राग्नेन प्रसवाय सावित्रो निर्वरुणत्वाय वारुणो मध्यत ऐन्द्रमालपते मध्यत एवेन्द्रियं यजमाने ददाति पुरस्तादैन्द्रस्य वैश्वदेवमालभते वैश्वदेवं वा अन्नमन्नमेव पुरस्ताद्धत्ते तस्मात् पुरस्तादन्नमद्यत ऐन्द्रमालभ्यमारुतमालभते विड्वै मरुतो विषमेवास्मा अनुबध्नाति यदि कामयेत यो वगतः सोपरुध्यतां योपरुद्धः सोऽवगच्छत्वित्यैन्द्रस्य लोके वारुणमालभेत वारुणस्य लोक ऐन्द्रम् पुरस्तादैन्द्रस्य वैश्वदेवमालभते वैश्वदेवं वा अन्नमन्नमेव पुरस्ताद्धत्ते तस्मात् पुरस्तादन्नमद्यत ऐन्द्रमालभ्यमारुतमालपते विड्वै मरुतो विषमेवास्मानुबध्नाति यदि कामयेत यो वगतः सोपरुध्यतां योपरुद्धः सोऽवगच्छत्वित्यैन्द्रस्य लोके वारुणमालभेत वारुणस्य लोक ऐन्द्रम् पुरस्तादैन्द्रस्य वैश्वदेवमालभते वैश्वदेवं वा अन्नमन्नमेव पुरस्ताद्धत्ते तस्मात् पुरस्तादन्नमद्यत ऐन्द्रमालभ्यमारुतमालपते विड्वै मरुतो विषमेवास्मानुबध्नाति यदि कामयेत यो वगतः सोपरुध्यतां योपरुद्धः सोऽवगच्छत्वित्यैन्द्रस्य लोके वारुणमालभेत वरुणस्य लोक ऐन्द्रम् य एवावगतः सोपरुध्यते योपरुद्धः सोऽवगच्छति यदि कामयेत प्रजामुह्येयुरिति पशून् व्यतिषजेत् प्रजा एव मोहयति यदभिवाहतोपां वारुणमालभेत प्रजावरुणो गृह्णीयाद्दक्षिणत उदञ्चमालभते पवाहतोपां प्रजानामवरुणग्राहाय प्रजावरुणो गृह्णीया दक्षिणत उदञ्चमालभते पवाहतोपां प्रजानामवरुणग्राहाय एवावगतः सोपरुध्यते योपरुद्धः सोऽवगच्छति
यदि कामयेत प्रजामुख्ये युरिति पशून् व्यतिशते प्रजा एव मोहयति यदविवाहतोपावारुणमालभेद प्रजावरुणो गृह्णीया दक्षिणदौदज्जमालभते पवाहतोपा प्रजानामवरुणग्राहाय प्रेतो यजमाने दधाति लोक ऐन्द्रगं सप्तत्रिगुंशच्च प्रेतो यजमाने दधाति लोक ऐन्द्रगं सप्तत्रिगुंशच्च प्रेतो यजमाने दधाति लोक ऐन्द्रगं सप्तत्रिगुंशच्च इन्द्रः पत्न्यामनुमया जयत्तां पर्यग्निकृतामुदसृजत्तयामनुरार्ध्नोत्यत्पर्यग्निकृतं पात्नीवतमुत्सृजति यामेव मनुरृद्धिमार्ध्नोत्तामेव यजमानरुध्नोति यज्ञस्य वा अप्रतिष्ठिताद्यज्ञः परा भवति यज्ञं परा भवन्तं यजमानोऽनुपरा भवति यदाज्येन पात्नीवतगं सर्गस्थापयति यज्ञस्य प्रतिष्ठित्यै यज्ञं प्रतितिष्ठन्तं यजमानोऽनु प्रतितिष्ठतीष्टं वपया भवत्यनिष्टं वशया च पात्नीवतेन प्रचरति तीर्थ एव प्रचरत्यथो एतर्ह्येवास्य यामस्त्वाष्ट्रो भवति त्वष्टा वैरेतसः सिक्तस्य रूपाणि विकरोति तमेव वृषाणं पत्नीष्वपि सृजति सोऽस्मै रूपाणि विकरोति पपया षट्त्रिगुंशच्च घ्नन्ति वा एतत् सोमै यदविशृण्वन्ति यत् सौम्यो भवति यथामृतायानुस्तरणीं घ्नन्ति तादृगेव तद्यदुत्तरार्धे वा मध्ये वा जुहुयाद्देवताभ्यः समदं दद्यात् दक्षिणार्धे जुहोत्येषा वै पितॄणां दिक्स्वायामेव दिशि पितॄन्निरवदयत उद्गात्रभ्यो हरन्ति सामदेवत्यो वै सौम्यो यदेव साम्नश्चम्बट्कुर्वन्ति तस्यैव स शान्तिरव
नन्दिवा एतत्सोमय्यदभिषुण्वन्ति यत्सौम्यो भवति यथा हृदायानुसरणि ग्रन्थि तादृगेव तद्यदुत्तराब्धे वामध्ये वा जुहुयात् देवताभ्यः दत्त्या दक्षिणार्धे जुहोत्येषा वै पितॄणां दिक्स्वायां देव दिशि पितृनिरवतयत उद्गारभ्यो हरन्ति सामदेवत्यो वै सौम्यो यदेव साम्नश्चम्बर्कुर्वन्ति तस्यैव स शान्तिरवः गृह्णिवा एतत्सोमय्यदभिषुण्वन्ति यत्सौम्यो भवति यथा व्रतायानुसरणीं नन्ति तादृगेव तद्यदुत्तराब्धे वामध्ये वा जुहुयात् देवताभ्यः समलं दद्या दक्षिणाब्धे जुहोत्येषा वै पितॄणां दिक्स्वायामेव दिशि पितृनिरवतयत उद्गातभ्यो हरन्ति सामदेवत्यो वै सौम्याय देव साम्नश्चम्बर्कुर्वन्ति तस्यैव स शान्तिरवः ईक्षन्ते पवित्रं वै सौम्य आत्मानमेव पवयन्ते य आत्मानन्न परिपश्येदि तासु स्यात् अभिदधिं कृत्वा वेक्षेत तस्मिन् ह्या आत्मानं परिपश्यत्यथो आत्मानमेव पवयते योगतमना स्यात् सो वेक्षेत यन्मे मनः परागतं यद्वा मे अपरागतम् राज्ञा सोमेन तद्वयमस्मासु धारयामसीति मन एवात्मन्दाधार ईक्षन्ते पवित्रं वै सौम्य आत्मानमेव पवयन्ते य आत्मानं न परिपश्येति तासु स्यादपि दधिं कृत्वा वेक्षेत तस्मिन् ह्यात्मानं परिपश्यत्यहो आत्मानमेव पवयते योगतमना स्यात् सो वेक्षेत यन्मे मनः परागतं यद्वा मे अपरागतम् सोमेन यद्वयमस्मासु धारयामसीति मन एवात्मन्दाधार ईक्षन्ते पवित्रं वै सौम्य आत्मानमेव पवयन्ते य आत्मानं न परिपश्येति तासु स्यादपि दधिं कृत्वा वेक्षेत तस्मिन् ह्यात्मानं परिपश्यत्यथो आत्मानमेव पवयते योगतमना स्यात् सो वेक्षेत यन्मे मनः परागतं यद्वा मे अपरागतम् राज्ञा सोमेन तद्वयमस्मासु धारयामसीति मन एवात्मन्दाधार न गतमना भवत्यपवै तृतीयसवने यज्ञः क्रामती जानादनी जानमभ्या आज्ञा वैष्णव्यर्चा घृतस्य यजत्यग्निः सर्वा देवता विष्णुर्यज्ञो देवता आश्चैव यज्ञं च दाधारोपागंशु यजति मिथुनत्वाय ब्रह्मवादिनो वदन्ति मित्रो यज्ञस्य स्विष्टं युवते वरुणो दुरिष्टं क्व तर्हि यज्ञः क्व यजमानो भवतीति यन्मयित्रावरुणीं वशामालभते मित्रेणैव देवता विष्णुर्यज्ञो देवता शैव यज्ञं च दातारो भागुंशु यजति मिथुनत्वाय ब्रह्मवादिनो वदन्ति मित्रो यज्ञस्य स्विष्टयुपते वरुणो दुरिष्टं पदरि यज्ञः क्व यजमानो भवतीति यन्मयित्रावरुणी वशामालभते मित्रेणैव विष्णुर्यज्ञो देवता शैव यज्ञं च दातारो भागुंशु यजति मिथुनत्वाय ब्रह्मवादिनो वदन्ति मित्रो यज्ञस्य स्विष्टयुवते वरुणो दुरिष्टं पदरि
ईत्रावरुणी वशामालभते मित्रेणैव यज्ञस्य स्विष्टगं शमयति वरुणेन दुरिष्टन्नार्तिमार्च्छति यजमानो यथा वैलाङ्गलेनोर्वरां प्रभिन्द्यन्त्येव वृक्सामे यज्ञं प्रभिन्तो यन्मयित्रावरुणीं वशामालभते यज्ञायैव प्रभिन्नाय मत्यमन्ववास्यति शान्त्यै यातयामानिव एतस्य छन्दागंसि य ईजानश्छन्दसामेषरसो यद् वशा यन्मयीत्रावरुणीं वशामालभते छन्दागस्येव प्रीणात्ययातयामत्वायाथो छन्दस्वेव रसं दधाति यज्ञस्य सृष्टगं शमयति वरुणेन दुरिष्टन्नार्तिमार्च्छति यजमानो यथा वैलाङ्गलेनोर्वरां प्रभिन्नन्त्येव वृक्सामे यज्ञं प्रभिन्नो यन्मयीत्रावरुणे वशामालभते यज्ञायैव प्रभिन्नाय मत्यमन्ववास्यति शान्त्यै यातयामानिव एतस्य सन्नागुंसि यैर्जानश्छन्दसामेषरसो यद्वशायन्मयीत्रावरुणे वशामालभते सन्नागस्येव पुनरा प्रीणात्ययातयामत्वाया पुरुषस्तस्येव रसं ददाति यज्ञस्य स्विष्टगं शमयति वरुणेन दुरिष्टं नातिमार्च्छति यजमानो यथा वैलाङ्गलेनोर्वरां प्रभिन्नन्त्येव वृक्सामे यज्ञं प्रभिन्नो यन्मयीत्रावरुणे वशामालभते यज्ञायैव प्रभिन्नाय मत्यमन्ववास्यति शान्त्यै यातयामानिव एतस्य सन्नागुंसि यैर्जानश्छन्दसामेषरसो यद्वशायन्मयीत्रावरुणे वशामालभते सन्नागस्येव पुनरा प्रीणात्ययातयामत्वायाथो छन्दस्येव रसं ददाति अवधाधारमित्रेणैव प्रीणाति षट्च अवधाधारमित्रेणैव प्रीणाति षट्च अवधाधारमित्रेणैव प्रीणाति षट्च देवा वा इन्द्रियम् देवा वा इन्द्रियम्